सप्तऋषीणाम् अष्टमसूनाम् नवग्रहाणाम् द्वादशादित्यानाम् त्रयोदश विश्वेषाम् देवानाम् चतुर्दश मनूनाम् पञ्चदशाहुतीनाम् षोडश कलानाम् त्रयोविंशति नक्षत्राणाम् सप्तविंशतिनक्षत्राणाम् त्रयस्त्रिंशोत्कोटिगीर्वाणधरुणीनाम् अविघ्नकृतः श्रीविनायकस्य च प्रसादेन अनयोर्दम्पत्योः विवाहमुहूर्तस्य सुतिथिम् सुवारम् सुलग्नम् सुचन्द्रम् सुचन्द्रतारापदम् कल्पयन्तु सर्वे ग्रहाः शुभमेकादशस्थानफलवरदा भवन्तु। पुरुषस्य श्रीमदारे नारायणस्याचिन्त्याशक्त्या प्रियमाणस्य महाजलोकस्य मध्ये परिभ्रममानानाम् अनेककोटिब्रह्माण्डानामेकतमे व्यक्ताव्यक्रमहलहङ्कार पृथिव्यक्तेजो वायव्याकाशाद्यावरुणैरावृतेऽस्मिन् महति ब्रह्माण्डखण्डयोर्मध्ये आधारशक्ति श्रीकूर्मवराह वैष्णवानन्द नागशेष दक्ष काष्ठ दिग्गजो परिप्रतिष्ठिते अतल वितल सुतल तलातल रसातल महातल पातालादि सप्तलोकानां परितले पूर्भुवः सुवर्म हर्जन